ஸ்ரீபாதுகாசகஸ்ரம் நாத பத்ததி தொடர்கிறது. ஸ்ரீமான் வெங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவர்யோ மே சந்நிதத்தாம் சதா ஹ்ருதி. பிரக்யாதானாம் பரிஷதி சதாம் प्रख्यातानां परिषदि सतां कारयित्वा प्रतिज्ञां प्रायेण त्वां प्रथितविभवां वर्णयन्ती मया त्वं पादन्यासक्रममनुगुणं प्राप्य रङ्गाधिराजात् पद्यारम्भान् गणयसि परं पादुके स्वैर्निदानैः विष्णोरस्मिन् पदसरसिजे वृत्तिभेदैर्विचित्रैः ऐदम्पर्यं निगमवचसाम् ऐककण्ठ्येन सिद्धम् इत्थं पुंसाम् अनिपुणधियाम् पादुके त्वं तदेव स्पृष्ट्वा सत्यं वदसि नियतं मञ्जुना सिञ्चितेन आम्नायैस्त्वम् अनितरपरैः स्तोतुमभ्युद्यतानां मध्ये भक्त्या मधुविजयिनः पादुके मोहभाजां शिक्षातत्त्वस्खलितवचसां शिक्षयस्येव पुंसां मात्रादीनि स्वयमनुपदम् मञ्जुभिः स्वैर्निनादैः लक्ष्मीकान्तं कमपि तरुणं रत्यया निष्पतन्तम्
रथ्यया निष्पतन्तम् रागाद्द्रष्टुं त्वरितमनसां रागात् द्रष्टुं त्वरितमनसां रागात् द्रष्टुं त्वरितमनसां राजधानीवधूनां राजधानीवधूनां प्रत्यादेशं भजति मधुरैः प्रत्यादेशं भजति मधुरैः प्रत्यादेशं भजति मधुरैः पादुके सिञ्चितैस्ते पादुके सिञ्जितैस्ते पादुके सिञ्जितैस्ते चेतोहारी कुसुमधनुषः चेतोहारी कुसुमधनुषः चेतोहारी कुसुमधनुषः सिञ्चिनी मञ्चुनादः सिञ्जिनी मञ्जुनादः सिञ्जिनी मञ्जुनादः रङ्गाधीशे सह कमलया रङ्गाधीशे सह कमलया रङ्गाधीशे सह कमलया साधरं यायजूकैः सादरं यायजूकैः सादरं यायजूकैः सारं दिव्यं सवनहविषां सारं दिव्यं सवनहविषां सारं दिव्यं सवनहविषां भोक्तुमाहूयमाने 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 नेधीयोभिर्निगमवचसां नेदीयोभिर्निगमवचसां नेदीयोभिर्निगमवचसां नित्यमंह प्रतीपैः नित्यमंह प्रतीपैः नित्यमंह प्रतीपैः प्रत्यालापं दिशति भवति प्रत्यालापं दिशति भवति प्रत्यालापं दिशति भवति पादुके सिञ्जितैस्वैः पादुके सिञ्जितैस्वैः पादुके सिञ्जितैस्त्वैः उपास्य नूनम् उपास्य नूनम् उपास्य नूनं मणिपादुके त्वां मणिपादुके त्वां मणिपादुके त्वां रङ्गेशपादाम्बुज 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 राजहंसीं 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 पत्युः प्रजानां प्रत्युः प्रजानाम् अलभन्दपूर्वम् अलभन्तपूर्वम् मञ्जुस्वनम् मञ्जुस्वनं वाहनराजहंसाः वाहनराजहंसाः अनादिमाया रजनीवशेन प्रस्वापभाजां प्रतिबोधनार्हं पश्यामि नित्योदित वासरस्य प्रभातनान्दीमिव पादुके त्वां शृणोतु रङ्गाधिपतिः
शृणोतु रङ्गाधिपतिः प्रजानां प्रजानाम् आर्तध्वनिं क्वापि आर्तध्वनिं क्वापि समुज्जिहानम् इतीव मत्वा मणिपादुके त्वं मन्दप्रचारैः मृदुसिञ्चितासि अन्ते ममार्तिं शमयिष्यतस्ताम् अग्रेसराणि आपततो मुरारेः श्रमोपपन्नः शृणुयां भवत्याः शीतानि पादावनि सिञ्चितानि स्वाधूनि रङ्गेश्वर पादरक्षे श्रोत्रैः पिबन्तस्त्व सिञ्चितानि पचन्त्यविद्योपचितान् अशेषान् अन्तर्गतान् आत्मविदः कषायान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।